कवचस्तोत्र अस्य श्री देवी कवचस्तोत्र महामन्त्रस्य अनुष्टुप् छन्द महालक्ष्मीर्देवता ह्राम्बीजं ह्रीं शक्ति ॐ कीलकम् श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियो मार्कण्डे वाच लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मवाच अस्ति गुह्यतमं विप्रा सर्वभूतोपकारव्यास्तु कवचं पुण्यं तत् शृणुषु महामुने प्रथमं शैलपुत्रीति चन्द्रखण्डेति क्रुष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमादेति षष्ठं कात्यायिनीति च सप्तमं कालरात्रिति महागौरीति चाष्टमं नवमं सिद्धिदा प्रोक्ता नवदुर्गा प्रकीर्तिता उक्तान्ये तानि नामानि ब्रह्मणैव महात्मना पत्नीना दिह्यमानस्तु शत्रुमद्ये विषमे दुर्गमे चैव भयार्ता शरणं गता न किञ्चित् अशुभं जनसङ्कटे न पदं तस्य पश्यामि शोकदुःखभयं नहि तेस्तु भक्त्या स्मृता नूनं तेषां मृत्युप्रचायते प्रेतसंस्तात्तु चामुण्डा वाराही महिषासना वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारीशिखिवाखना रामी हंससमारूढा सर्वाभरणपूषिता नानाभरणशोभाढ्या नानारत्नैश्च शोभिता दृश्यन्ते रतमारूढा देव्या कोपसमन्विता शङ्घं चक्रं गदां शक्ति फलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च इन्दायुधं त्रिशूलं च शार्कायुधमनुत्तमं दैत्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्दायुदानित्वं देवानां च हिताय च महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यां दक्षतु मामैन्द्री आग्नीयामग्निदेवता दक्षिणे चैव वाराही नैविद्यां खड्गधारिणी ऋतीच्यां वारुणी रक्षे वायव्यामृतवाहिनि रक्षेदु दीच्याम कौवेरी ईशान्यं शूलधारिणी मूर्तम ब्रह्माणि मे रक्ष अदस्त्वाम् वैष्णवीतदा एवम् देशदिशो रक्षेद चामुण्डा सबवाहनना जयामि चाग्रता पादु विजया पादु पृष्ठदा अजिता वामपार्श्वेत्तु दक्षिणे चाबराजिता शिखामुद्योदिनी उमा उमामूर्ध्नि व्यवस्थिता मालाधरि ललाडे च रक्षे यशस्विनी नेत्रयो चित्रखण्डाच्च यमखण्डाच्च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोतयोर्विन्द्यवासिनी कपालौ कालिकारे कन्नमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्टे च चर्चिका अथरे चामृतगला जिह्वायां तु सरस्वती दन्तां रच्चुकौमारी कण्डमध्ये तु चण्डिका खण्डिकां चित्रखण्डा च महामाया च तालुगे कामाक्षी चिबुकं रक्षे वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्टवंशे धनुर्धरी नलिकाम् नळगोबरी खड्गधारुण्यभो स्कन्दो बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिगा चाङ्गुलीषु च नखा चूलेश्वरी रक्षेत् कुक्षिं रक्षेन्मलेश्वरी स्तनो रक्षेन्महालक्ष्मि मनश्शोगविनाशिनी हृदयं देवी उदरं शूलधारिणी नाभिं च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तदा भूतनाताच्छमेन्द्रम् मे भूतम् महिषवाहिने। हिने कट्याम भगवदे रट् जानुनी विन्दे वासिनी जङ्गे महाबलो प्रप्ता जानु मध्ये विनायगी भूलफेयो नरसिंखी च पादवृष्टे अमित उजसि पादां श्रीधरी च पादतत् चलवासिनी केषांश्चैवी रो कौबेरी त्वचीश्वरी तदा रक्तमज्जा वसां मांसान्यस्ति मेधांसि पार्वती आन्द्राणि कालरात्रि तु वित्तं च मुडेश्वरी पद्मावधि पद्मकोशे कफे चूडामणिस्तदा ज्वालामुखी नः ज्वालाम् सर्वसन्दिषु ब्रह्माणि मे रक्षेत् छायां चक्रेश्वरी तदा अहङ्कारं मनो बुद्धिं त्यक्षेन्मे धर्मचारिणि प्राणाबानौ तदा व्यानं समानो दानमेव च यशकीर्तिं च लक्ष्मिं च सदा रक्षतु चक्रिणि गोत्रमिन्द्राणि मे रक्षत् पशून्मे रक्षचण्डिके पुत्रान् महालक्ष्मीं भार्यां रक्षतु भैरवी मार्गं क्षेमगरी रक्षे विजयात् सर्वदा स्थिता रक्षाहीनं तु यत् स्थानं वर्जिनं तव जयनतु तत्सर्वं रक्ष मे देवि जेन्दी पावनाशिनी पदमेकं न गच्छतु शुभमात्मना कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभश्च तत्रा विकामिक यं चिन्तयते कामं निश्चितं परमैश्वर्यमदुलं प्राप्स्यते मूदले पुमान् निर्भयो जायते मर्त्य सङ्ग्रामेश्व त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतपुमान् इदं तु देव्या देवानाम देवानामभिदुर्लभं ज्यपटे प्रयतो नित्यं त्रिसन्ध्यां श्रद्धेयान्यता देवी कला भवेत्तस्य त्रैलोक्ये चापराजिता जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जिता नश्यन्ति व्यादय सर्वे लोता विस्पोडादयः स्थावरं जंगमं च अवि कृत्रिमं च अवि आपि चराणि सर्वाणि मन्द्रयन्द्राणि भूदले भूजरा खेचरा छैव जलजाशोबदेシका सहजा पोलजामाला टाकिनी शाकिनी तदा अन्दरीश दाकिन्यश्च महाबला ग्रहपोदपि शाशाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताल कुष्माण्डभैरवादय नश्यन्ति दर्शनार्थस्य कवजे प्रति संस्थिते मनोन्नतिर्भवेद्राज्ञा तेजो वृद्धिकरम् परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशदिं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं तिष्ठेत् स शैलवनकाननं तावतिष्ठति मेदिन्यां सन्तति पुत्रपौत्रकी देहान्ते परमं स्थानम् इत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादता इति श्रीदेवी कवचम् समाप्तम् ॐ श्रीमहादेवे नमः